जय बोलिए आचार्य श्री पूज्य पाद स्वामी महाराज की जय। यस्य स्वयं स्वभावाप्ति रभावे कृत्न कर्मणा तस्मै संज्ञान रूपाय नमोस्तु परमात्मने। योग्योपादान योगेन दृष्टः स्वर्णता मता द्रव्यादिस्वादि संपत्ता वात्मनोऽप्यात्मता मता वरं मृतैः पदं दैवं नामृतैर्वत नारकम् छाया तपस्थयोर्भेदः प्रतिपालयतोर्महान् यत्र भावः शिवं दत्ते दौकी यद्दूरवर्तिनि यो नयत्याशु गभ्यूतिं क्रोशार्धे किं ससीदते हृषीकजमनातङ्कं दीर्घकालोपलालितं नाके नाकौकसां सौख्यं नाके नाकौकशामिव वासनामात्रमेवैतत् सुखं दुःखं च देहिनां तथा विद्वेजयन्ते ते भोगारोगा इवापदि मोहेन संवृतं ज्ञानं स्वभावं लभते नहि मत्तः पुमान् पदार्थानां यथा मदनको द्रवै वपुर्गृहं धनं दारा पुत्रा मित्राणि शत्रवः सर्वथान्यस्वभावानि मूढः स्वानि प्रपद्यते दिग्देशेभ्यः खगायित्य संवसन्ति नगे नगे स्वस्वकार्यवसाद्यान्ति देशे दिक्षु प्रगे प्रगे विराधकः कथं मन्त्रे जनाय परिकुप्यति त्र्यङ्गुलं पातयन् पद्भ्यां स्वयं दण्डेन पात्यते रागद्वेषद्वयी दीर्घ नेत्राकर्षणकर्मणा अज्ञानस्तुचिरं जीवा संसाराब्धौ भ्रमत्यतौ विपद्भव पदावर्ते पदिके वातिवायते यावत्तावद्भवन्त्यन्याः प्रचुरा विपदः पुरः दुरर्जेनासुरक्षेण नश्वरेण धनादिना स्वस्थं मन्यो जनः कोऽपि ज्वरवानि विसर्पिता विपत्तिमात्मनो मूढा परेशामिव नेक्षते दह्यमाने मृगाकीर्ण वनान्तरतरुस्तवत् आयुर्वृद्धिक्षयोत्कर्ष हेतुं कालस्य निर्गमं वाञ्छितां धनिनामिष्टं जीवितात् सुतरां धनं त्यागाय श्रेयसे वित्तमवित्तः सञ्चिनोति यः स्वशरीरं च पङ्केन स्नास्यामीति विलिम्पति आरम्भे तापकान् प्राप्ता वतृप्ति प्रतिपादकान् अन्ते सुदुस्तजान् कामान् कामं कः सेवते सुधी भवन्ति प्राप्यत्तङ्गमशुचीनि शुचीन्यपि सकाया सन्ततापायस्तदर्थं प्रार्थना वृथा यज्जीवस्योपकाराय तद्देहस्यापकारकं यद्देहस्योपकाराय तज्जीवस्यापकारकम् इतश्चिन्तामणिर्दिव्य इतः पिण्याकखण्डकं ध्यानेन चेदुभे लभ्ये क्वाद्रियन्तां विवेकिना स्वसंवेदन सुव्यक्तस्तनुमात्रो निरत्ययः अत्यन्तशौक्यवानात्मा लोकालोकविलोकनः संयम्यकरणग्राममेकाग्रत्वेन चेतसः आत्मानमात्मवान् ध्यायेदात्मनैवात्मनि स्थितम् अज्ञानोपास्तिरज्ञानं ज्ञानं ज्ञानिसमाश्रया ददाति यत्तु यस्यास्ति सुप्रसिद्धमिदं वचः परिसहाद्यविज्ञानादाश्रवस्य निरोधिनी जात्येध्यात्मयोगेन कर्मणामाशु निर्जरा कटश्च कर्ताहमिति सम्बन्धः स्याद्वयोर्द्वयो ध्यानं ध्येयं यदात्मैव सम्बन्धः कीदृशस्तदा वद्यते मुच्यते जीवः सममो निर्ममः क्रमात् तस्मात् सर्वप्रयत्नेन निर्ममत्वं विचिन्तयेत् एकोऽहं निर्ममः शुद्धो ज्ञानी योगीन्द्रगोचरा बाह्याः संयोगजा भावा मत्तः सर्वेऽपि सर्वथा दुःखसन्दोहभागित्वं संयोगादिह देहिनां त्यजाम्येनं ततः सर्वं मनोवाक्कायकर्मभिः न मे मृत्युः कुतो भीतिर्न मे व्याधिः कुतो व्यथा नाहं बालो न वृद्धोऽहं नायुवैतानि पुद्गले भुक्तोज्झिता मुहुर्मोहान् मया सर्वेऽपि पुद्गला उच्छिष्टिश्च्युतिष्वद्य मम विज्ञस्य का स्पृहा कर्म कर्म हितावन्धि जीवो जीवहितस्पृहा स्वस्वप्रभावभूयस्त्वे स्वार्थं को वा न वाञ्छति परोपकृतिमुत्सृज्य सोपकारपरो भव उपकुर्वन् परस्याज्ञो दृश्यमानस्य लोकवत् गुरूपदेशादभ्यासात् संवित्ते स्वपरान्तरं जानाति य स जानासि मोक्षसौख्यं निरन्तरं स्वस्मिन् सदभिलाषित्वा दभीष्टज्ञापकत्वतः स्वयं हितप्रयुक्तृत्वा दात्मैव गुरुरात्मना नाज्ञो विज्ञत्वमायाति विज्ञो नाज्ञत्वमृच्छति निमित्तमात्रमन्यस्तु
गतिर्धर्मास्तिकायवत् अभवच्चित्तविक्षेप एकान्ते तत्त्वसंस्थितः अभ्यस्येदवियोगेन योगी तत्त्वं निजात्मना यथा यथा समायाति संवित्तौ तत्त्वमुत्तमं तथा तथा न रोचन्ते विषयाः सुलभा अपि यथा यथा न रोचन्ते विषयाः सुलभा अपि तथा तथा समायाति संवित्तौ तत्त्वमुत्तमम् निशामयति निःशेषमिन्द्रजालोपमं जगत् स्पृहयत्यात्मलाभाय गत्वा न्यत्रानुतप्यते इच्छत्येकान्तसंवासं निर्जनं जनितादरः निजकार्यवशात् किञ्चि दुःख्वा विस्मरति द्रुतं ब्रुवन्नपि न ब्रूते गच्छन्नपि न गच्छति स्त्रीकृतात्मतत्त्वस्तु पश्यन्नपि न पश्यति किमिदं कीदृशं कस्य कस्मात् क्वेत्य विशेषयन् स्वदेहमपि नावैति योगी योगपरायणः यो यत्र निवसन्नास्ते स तत्र कुरुते रतिं यो यत्र रमते तस्मादन्यत्र स न गच्छति अगच्छंस्तद्विशेषाणामनभिज्ञश्च जायते अज्ञाततद्विशेषस्तु बध्यतेनाभिमुच्यते परः परस्ततो दुःखमात्मैवात्मा ततः सुखम् अत एव महात्मानस्तन्निमित्तं कृतोद्यमाः अविद्वान् पुद्गलद्रव्यं योऽभिनन्दति तस्य तत् न जातु जन्तोः सामीप्यं चतुर्गतिषु मुञ्चति आत्मानुष्ठाननिष्ठश्च व्यवहारबहिस्थिते जायते परमानन्दः कश्चिद् योगेन योगिना आनन्दो निर्दहत्युद्धं कर्मेन्धनमनारतं नाचाशौ खिद्यते योगी बहिर्दुःखेष्वचेतनः अविद्याभिधुरं ज्योतिः परं ज्ञानमयं महत् तत्प्रष्टव्यं तदिष्टव्यं तद्द्रष्टव्यं मुमुक्षुभिः जीवोऽन्यः पुद्गलश्चान्य इत्यसौ तत्त्वसङ्ग्रहः यदन्यदुच्यते किञ्चित् तोस्तु तस्यैव विस्तरः इष्टोपदेशमिति सम्यगधीत्य धीमान् मनापमानसमतां स्वमताद्वितन्य मुक्ताग्रहो विनिवसन् सजनेव नेवा मुक्तिश्रियं निरुपमामुपयाति भव्या।